नारायण अखिलगुरो भगवन्नमस्ते। प्रीत्या तैथ्यस्तव तनुमहः प्रेक्षणात् सर्वथापि भामाराध्यन् अजितरचयन् अञ्जलिं सञ्जखाद। मत्तः किं ते समभिलक्षितं बिभ्रसूनो वदध्वं व्यक्तं भक्तं भवनमवनी वाबि शर्वं प्रदास्ये। दामक्षीणां फलिकिरमुबा कर्ण्यकारुण्यपूर्णोऽपि अस्योत्सेहं समयितुमनाः दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासि तत्त्वं शर्वं देहीति तु निकथिते कस्य हास्यं न वा स्यात्। विश्वेशं मां त्रिपदमिह किं याचसे पालिसस्त्वं शर्वां भूमिं वृणु किममुनेत्यालभत्वां सतृप्त्यन्। यस्माद्धर्भात् त्रिपदपरिभूर्द्यक्षमक्षेपवादान् पन्दञ्चासावगमदतदर्होऽपिकाडोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नाभिदुष्येत् इत्युक्तेऽस्मिन् वरद भवते तादुकामेदतोऽयं। तैथ्याचार्यस्तव खलु परि शार्दिनः प्रेरणार्थं मामातेयं हरिरयमिति व्यक्तमेवाबभाषे। याचत्येवं यदिश भगवान् पूर्णकामोऽस्मि सोऽहं तास्यां एव स्थिरमिति वदन् काव्यसप्तोऽभितैत्यः विन्ध्यावल्या निजतयितया तत्तपाध्यायदुप्यं चित्रं चित्रं सकलमभिष प्रापयद्धोऽयपूर्वम्। निस्सन्देहं तिदिकुलपथौ त्वय्यशेषार्पणं तद् व्याधन्वाने मुमुचुऋषयः सामराः पुष्पवर्षं। दिव्यं रूपं तव च तदितं पश्यतां विश्वभाजाम् उच्चैरुच्चै आवृतवती कृत्य विश्वाण्डपाण्डम्। द्वत्पादाख्रं निजपदकदं पुण्डरीकोक्तोऽसौ कुण्डीथो यै असि च तपुनात्यज्जलं विश्वलोकान्। हर्षोत्कर्षात् सुबहुननृते केचरै उत्सवेऽस्मिन् पेरीं निघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली। तावत्तैथ्याद्वनुमतिमृते पर्थुरारब्धयुक्ताः ते वो भेदै भवदनुचरै सङ्गदा भङ्गमाभन्। कालात्मायं वसति पुरतो यद्वशात् प्रार्जिता स्मः किं वो युद्धै इति बलिगिरा तेदपादालमाबुः। पाशैर्बद्धं पदकपदिनां दैत्यमुच्चैरवादीः तार्थीकं दिश मम पदं किन्न विश्वेश्वरोऽसि। पादं मूर्ति प्रणय भगवन् इत्यकम्बं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तविद्वाम्। तर्पोचित्यै विहितमखिलं दैत्यचित्तोऽसि पुण्यैः लोकस्ते स्तुतिरितिव विजयी वासवत्वं च पश्चात्। मत्सायुज्यं भजन पुनरिति यन्वगृह्णापलिं तं बिभ्रैः सन्तानितमकवरः पाहि वाधालयेश।